अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कृषकेभ्यः अर्पयेत् बृहदुपायनम्। 61 संख्याकानाम् उच्चोत्पादनयुक्तानां शस्यानां नवाधिकशतप्रकारान् असौ विमोचयेत्। पश्चिमबङ्गालराज्ये एकस्याः चिकित्सिकायाः हत्यायाः विरुद्धं कोलकातातः दिल्लीं यावत् चिकित्सकाः विरोधप्रदर्शनं कुर्वन्ति। भारतीयचिकित्सासङ्घेन 48 होराभ्यन्तरे न्यायार्थमाग्रहः क्रियमाणः। देशे प्रायः सर्वत्र विरोधप्रदर्शनानि। भारतीय जनता पार्टी इत्येतत् दलम् अद्य देशे त्रिवर्णध्वजयात्राम् आरभेत। हर घर तिरंगा इत्यभियानान्तर्गतम् उत्तरप्रदेशे 5 कोटि त्रिवर्णध्वजोत्तोलनस्य लक्ष्यम्। ऋतुविज्ञानविभागेन देशे अनेकत्र ख्यापितं वृष्टेः अनुमानम्। दिल्ल्याम् अथ राष्ट्रियराजधानीक्षेत्रे च वृष्टिः प्रवर्तमाना अस्ति। हिमाचलप्रदेशे भूस्खलनेन तावत् मण्डी कुल्लू राजमार्गः अवरुद्धः। संयुक्तराष्ट्रस्य मुख्यालयात् लण्डन् नगरं यावत् बांग्लादेशे हिन्दुजनेषु आक्रमणप्रपीडनविरुद्धं ह्यः बांग्लादेशे द्वितीयदिने अपि हिन्दुजनैः विहितं पुनरपि विरोधप्रदर्शनम्। अथ क्रीडायाः महाकुम्भः पेरिस् ओलम्पिक् इति अद्य समाप्यमानः। स्टेड् डी फ्रान्स् इत्यत्र भव्यस्य समापनकार्यक्रमस्य आयोजनं भवेत्। मनु भाकर PR श्रीजेश इत्येतौ स्याताम् अद्य भारतीयदलस्य ध्वजवाहकौ। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् उच्चोत्पादक जलवायुनुकूल जैव सुदृढीकृतानाम् 61 संख्याकानां शस्यानां नवाधिकशतप्रकारान् प्रवर्तयेत्। असौ कार्यक्रमावधौ कृषकैः वैज्ञानिकैः च सह संवादमपि साधयेत्। प्रधानमंत्री कार्यालयेन विज्ञापितं यत् प्रवर्त्यमानानां शस्यानां नवाधिकशतप्रकारेषु 61 संख्याकाः 34 कृषिपराः 27 समुद्यानपराः च शस्याः अन्तर्भूताः सन्ति। प्रधानमंत्री ह्यः वायनाड स्थलं सम्प्राप्य भूस्खलन-प्रभावितक्षेत्राणां विमान-सर्वेक्षणं विहितवान्। केरलस्य मुख्यमंत्री पिनराई विजयन् इत्यसौ अथ राज्यपालः आरिफ मोहम्मद खान इत्यसौ च प्रधानमन्त्रिणा सह आस्ताम्। ध्यातव्यमस्ति यत् जुलै मासस्य 30 दिनाङ्के प्रातःकाले वायनाडनगरस्य चूरलमाला, मुण्डक्कै, अट्टामाला इत्येतेषां समीपवर्तिषु ग्रामेषु भूस्खलनरूपा आपदा आगता, यया अद्यावधि 26,200 मृतकानाम् अभिज्ञानम् आधिकारिकतया पुष्टिः च अभवत्। साहाय्यसमुद्धारक्रमे अपि सेना, तटरक्षकबल, नौसेना, राष्ट्रियापत्प्रतीकारबल, वनविभागाग्निशमनबलानि दुष्प्रभावितजनानाम् अन्वेषणे बहुकष्टानि अन्वभवन्। यद्यपि जनान् अन्वेष्टुम् आधुनिकप्रविधेः उपयोगः अपि जातः, सम्प्रति दुष्प्रभावितक्षेत्रेषु पुनर्वासरूपम् आह्वानमपि सम्मुखमस्ति। तावत् प्रधानमंत्री मेपडी स्थिते साहाय्यकेन्द्रे विनाशकारिण्या आपदया पीडितान् जनान् सम्मिलितवान्। भारतीय जनता पार्टी इति दलं सामान्यजनेषु राष्ट्रप्रेमभावनां संवर्धयितुम् अद्य आरभ्य देशे त्रिवर्णध्वजयात्राम् आरभते। अगस्ट मासस्य 11 दिनाङ्कतः 13 दिनाङ्कं यावत् प्रत्येकस्मिन् विधानसभाक्षेत्रे एषा त्रिवर्णध्वजयात्रा आयोज्येत। भाजपादलस्य युवमञ्चस्य कार्यकर्तारः स्वस्वविधानसभाक्षेत्रेषु त्रिवर्णध्वजयात्राम् अनुष्ठास्यन्ति।
मोदी प्रशासनस्य हर घर तिरंगा अर्थात् प्रतिगृहं त्रिवर्णध्वजः इत्येतदभियानं सफलीकर्तुं योगी प्रशासनं पूर्णतया प्रतिबद्धमस्ति। दलेन उत्तरप्रदेशे प्रायः 5 कोटिध्वजानां समुत्तोलनस्य लक्ष्यं स्थापितमस्ति। भारतस्य विदेशमन्त्री डॉक्टर एस जयशंकरः मालदीवदेशस्य राष्ट्रपतिं मोहम्मद मुइज्जू इत्येतं सम्मिलितवान्। सम्मेलनक्रमे डॉक्टर एस जयशंकरः देशद्वयगतं सम्बन्धं दृढयितुं भारतस्य प्रतिबद्धतां प्रकटितवान्। एतेन देशद्वयस्य जनाः लाभान्विताः भवेयुः इत्यपि असौ प्रत्यपादयत्। मालदीवदेशस्य राष्ट्रपतिः मोहम्मद मुइज्जू इत्यसौ अवदत् यत् भारतदेशः सर्वदा अस्माकं निकटतमः अमूल्यः च सहयोगी अस्ति। मालदीवदेशस्य राष्ट्रपतिः मोहम्मद मुइज्जू इत्यसौ पुनरपि उक्तवान् यत् द्वयोः देशयोः मध्यगतम् ऐतिहासिकं निकटसम्बन्धं सुदृढं कर्तुं मदीया पूर्णप्रतिबद्धता अस्ति इति। वरिष्ठः भारतीय प्रशासनिकाधिकारी डॉक्टर टी.वी. सोमनाथन् इत्यसौ मन्त्रिमण्डलीयः सचिवः नियुक्तः जातः। असौ अगस्ट मासस्य 30 दिनाङ्के अग्रिमवर्षद्वयं यावत् कार्यभारं स्वीकर्तुं सिद्धः। डॉक्टर सोमनाथन् इत्यसौ तमिलनाडु संवर्गस्य 87-19-शततमवर्षस्य भारतीय प्रशासनिकाधिकारी अस्ति। वस्तुतः टी.वी. सोमनाथन् इत्यस्य पार्श्वे प्राशासनिकसेवानां दीर्घकालिकः अनुभवः अस्ति। तेन इतः पूर्वमपि अनेकेषु महत्त्वपूर्णेषु पदेषु स्वीयः योगः प्रदत्तः अस्ति। राष्ट्रकवेः मैथिली शरण गुप्तस्य 38-अधिकैकशततमीं जन्मजयन्तीम् आलक्ष्य ह्यः मैथिली शरणगुप्तवर्याय श्रद्धाञ्जलिं समर्पयितुं दिल्ल्यां कार्यक्रमविशेषस्य आयोजनं जातम्। अत्र मुख्यतया ब्रिटेनदेशेन भारतीय न्यायावधारणाधारेषु विषयेषु नवविधीनां विषये अपि चर्चा आयोजिता जाता। समारोहस्य मुख्यातिथिः रक्षामन्त्री राजनाथ सिंह अत्र आभासीयमाध्यमेन उपस्थितः भूत्वा सन्दिष्टवान् यत् अस्माभिः सर्वादौ देशविषये सुचिन्तितव्यम् इति। एतस्य चर्चापरस्य कार्यक्रमस्य अध्यक्षताम् इलाहाबादोच्चन्यायालयस्य न्यायाधीशः न्यायमूर्तिः च अनीशकुमार गुप्तः वहितवान्। हमारा कानून कैसा हो, हमारी कानून व्यवस्था कैसी हो, उसी विषय को लेके आज ये जो नए कानून बने हैं, भारत की आत्मा को समाहित करने का प्रयास किया गया है। इसके लिए सरकार और प्रधानमंत्री जी को और बाकी सभी लोग जो इस विषय में आगे रख के जिम्मेदार हुए, उन सबको बहुत बहुत साधुवाद। केंद्रीय मंत्री अमित शाहः नवदिल्ल्याम् इक्षुजैवोर्जाद्योगाधारितम् आयोजितं सम्मेलनं सम्बोधितवान्। तेन उक्तं यत् मोदीवर्यस्य प्रधानमन्त्री पदभारग्रहणानन्तरं देशः सर्वेषु क्षेत्रेषु प्रगतिं कुर्वन् अस्ति। तेन इक्षुसमुद्योगविषये उक्तं यत् देशः एतस्मिन् क्षेत्रे अपि तीव्रतया प्रगतिं करोति इति। नरेंद्र मोदी जी के प्रधानमंत्री बनने के बाद देश के हर क्षेत्र में प्रगति हुई है। शुगर इंडस्ट्री की भी बहुत प्रगति हुई। 2013-14 में शुगर केन का एरिया 5 मिलियन हेक्टेयर था और आज 10 ही साल में 6 मिलियन हेक्टेयर तक पहुंचाने में सफलता हमें मिली है। मतलब 18% की वृद्धि हुई। एकः वृक्षः मातुः कृते इत्यभियानान्तर्गतं लोकसभाध्यक्षः ओम बिड़लाः दिल्लीस्थिते आवासे पादपारोपणं कृतवान्। ओम बिड़लाः उक्तवान् यत् पर्यावरणसंरक्षणस्य महासङ्कल्पे युवजनाः अपि संयोजिताः भवेयुः, यतः सामूहिकसहभागितया एव प्रकृतिः समृद्धा भविष्यति। एतस्मिन् अवसरे दिल्ल्याः उपराज्यपालः विनयकुमार सक्सेनाः अपि उपस्थितः आसीत्। प्रचण्डवृष्ट्या चक्रवातकारणाच्च हिमाचलप्रदेशे भूस्खलनेन 97 मार्गेषु यातायातः अवरुद्धः अस्ति। तत्रैव मण्डीतः कुल्लूं यावत् 21 संख्याके राष्ट्रीये राजमार्गे यातायातः पूर्णतया अवरुद्धः अस्ति। देशस्य शेषभागेषु वस्तुतः ऋतुविज्ञानविभागेन राष्ट्रीयराजधानीक्षेत्रेण सह अनेकेषु राज्येषु वृष्टेः पूर्वानुमानमपि
ख्यापितम् अस्ति। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अयोध्यायाः मिल्कीपुरे भगवतः श्रीरामस्य मूर्तेः प्राणप्रतिष्ठां विहितवान्। ततः अनन्तरमसौ स्वीये सम्बोधने विपक्षम् आक्षिप्तवान्। तेन उक्तं यत् ये रामकृष्णौ न मन्यन्ते तेषाम् अभिज्ञानम् आवश्यकमस्ति। मुख्यमंत्री योगी आदित्यनाथः उक्तवान् यत् अद्यत्वे यदि विश्वस्य कस्मिंश्चित् कोणे हिन्दूजनः प्रताडितः भवति तर्हि एते किमपि न वदन्ति न वदिष्यन्ति च, यतः एतेन तेषां मतकोशः प्रभावितः जायते इति धिक्। जिन लोगों के मन में ये कोई भाव नहीं कि दुनिया के किसी कोने में कोई हिंदू प्रताड़ित हो रहा है तो उसके प्रति आवाज उठा सके, क्योंकि उसमें भी उन्हें लगता है कि अगर हम आवाज उठाएंगे तो कहीं यहां उनका वोट बैंक न खिसक जाए। वोट बैंक भी जिनको दुनिया के अंदर होने वाले किसी अत्याचार में वोट बैंक दिखाई देता हो, वो आपके हितैषी कैसे हो सकते हैं? ये जो सबके मुंह सिले हुए हैं, इसलिए सिले हुए हैं क्योंकि इनके मालूम है कि बांग्लादेश को हिंदू उनका वोटर नहीं होगा। बांग्लादेशे विरोधप्रदर्शनं साम्प्रतमपि अनारतं वर्धमानमस्ति। प्रदर्शनकारिणां छात्राणां विरोधात् पश्चात् बांग्लादेशस्य मुख्यन्यायाधीशः ओबैदुल हसनः स्वीयपदात् त्यागपत्रं प्रदत्तवान्। प्रदर्शनकारिणः तस्य आवासं यावदपि प्रदर्शनं कृतवन्तः। प्राप्तसूचनानुसारं प्रदर्शनकारिणः मुख्यन्यायाधीशं समेत्य सर्वेभ्यः न्यायाधीशेभ्यः एकहोराभ्यन्तरे एव त्यागपत्रं प्रदातुम् उक्तवन्तः। विवर्धमाने विरोधप्रदर्शने बांग्लादेशस्य मुख्यन्यायाधीशः अन्ततो गत्वा त्यागपत्रं प्रदत्तवान्। तावत् एतन्मध्ये संयुक्तराष्ट्रस्य मुख्यालयात् लण्डननगरं यावत् बांग्लादेशे हिन्दुजनेषु आक्रमणप्रपीडनविरुद्धं प्रदर्शनं जायमानमस्ति। ह्यः बांग्लादेशे अपि द्वितीयदिने हिन्दुजनैः विहितं पुनरपि विरोधप्रदर्शनम्। क्रीडायाः महाकुम्भः पेरिस् ओलम्पिक् इति अद्य समाप्यमानः अस्ति। स्टेड् डी फ्रान्स् इत्यत्र भव्यस्य समापनकार्यक्रमस्य तत्रायोजनं भवेत्। तावत् भारतपक्षतः मनु भाकर PR श्रीजेश इत्येतौ भारतीयदलस्य ध्वजवाहकौ स्यातां। समापनसमारोहस्य परम्परानुसारम् 28-अधिक-2000 ओलम्पिक् प्रतियोगितानां समायोजकाय संयुक्तराज्यामेरिकादेशाय ओलम्पिक् ध्वजः अर्पयिष्यते। प्रियवीक्षकाः, वार्तावल्याः च समीक्षकाः, अत्र भवतः सर्वान् संस्कृतानुरागजनान् वयं सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् प्रातः 7:30 भवद्भिः द्रष्टुं शक्यते। तावत् पश्यन्तु 55-अधिक-400तमस्य अङ्कस्य लघुप्रचारचलच्चित्रम् एतत्। तृष्णा विद्यति बाणवत् IKS इति भारतीयज्ञानपरम्पराम् अपि आश्रित्य इतोपि विकल्परूपेण प्रदत्तं वर्तते। शिवं शङ्करं शम्भुमीशानमीडे। एतेन सहैव वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।